गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुःसाक्षात्परब्रह्म तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः तस्मै श्री गुरवे नमः पञ्चषष्ठितमः अध्यायः श्रीरामकृष्णस्य भक्तवात्सल्यं षडशीत्युत्तर अष्टादशशततमवर्षस्य एप्रिल् मासस्य एकविंशः दिनाङ्कः चैत्रकृष्णतृतीया बुधवासरः नरेन्द्रमास्तरौ काशीपुरस्य उद्याने विहरन्तौ संलपन्तौ स्तः नरेन्द्रः स्वगृहस्य आर्थिकसमस्यां परिहर्तुम् इतोपि न शक् इति कारणात् भृशं चिन्ताग्रस्तः अस्ति नरेन्द्रः मह्यं विद्यासागरस्थशालायाः उद्योगः मास्तु एव गयां गन्तुं चिन्तयन्नस्मि तत्र कस्मैचित् भूस्वामिने मेनेजरः आवश्यकः इति अस्मिन् जगति भगवान् इत्येषः नास्ति एव मास्टरः हसन् इदानीं त्वम् एवं वदन्नसि किन्तु अग्रे त्वं कदापि एवं न वदिष्यसि भगवत्साक्षात्कारमार्गे सन्देहः इति एकः स्तरः अस्ति भगवत्साक्षात्कारं प्राप्तुम् इच्छुकः एतादृशस्तरान् तीर्त्वा अग्रे गच्छेत् केवलं तदा एव तेन भगवत्साक्षात्कारः लभ्यते इति परमहंसः वदन् भवति नरेन्द्रः अहं यथा एतं वृक्षं पश्यामि तथा कोऽपि भगवन्तं दृष्टवान् अस्ति वा मास्थरः परमहंसः अस्ति खलु नरेन्द्रः तथा दृष्टवानस्मि इति वदति यत् तस्य कारणं तस्य चित्तभ्रमणं स्यात् मास्टरः यस्यामवस्थायां व्यक्तिः यत् पश्यति तस्यामवस्थायां तेन तत् सत्यम् इत्येव दृश्यते त्वम् उद्यानं गतवानसि इव तव स्वप्नः अभवत् इति भावय त्वं यावदवधि तथा स्वप्नं पश्यन् भवसि तावदवधि तव कृते तदुद्यानं यथार्थं किन्तु यदा तव जागरा भवति तदा तदुद्यानं मिथ्यारूपेण भासते यस्यामवस्थायां भगवत्साक्षात्कारः शक्यते तामवस्थां तव मनः आप्नोति चेत् तदा सत्यस्य बोधः भवति नरेन्द्रः मह्यं सत्यम् आवश्यकम् अस्ति तद्दिने एतद्विषये परमहंसेन साकम् एव अहं भृशं वादं कृतवानस्मि मास्तरः किं प्राचलत् नरेन्द्रः सः केचन मां भगवान् इति व्यपदिशन्तः सन्ति इति माम् अवदत् तदर्थम् अहम् अवश्यं चेत् सहस्रशः जनाः तथा घोषणं कुर्वन्तु तत् सत्यम् इति यावदवधि मम न भासते तावदवधि अहं भवन्तं तथा न व्यपदिशामि इति अवोचं तदा सः अनेके यत् प्रतिपादयन्ति तदेव सत्यं तदेव धर्मम् इति अब्रवीत् तदर्थं मया उक्तं यावत्पर्यन्तं तत् सत्यम् इति मम बोधः न भवति तावत्पर्यन्तम् अन्येषां वचनम् अहं न विश्वसिमि इति मास्टरः हसन् बर्क्ले कोपर्निकस् इत्यादीनां पाश्चात्यपण्डितानां मनोभाववत् तव मनोभावः अस्ति सूर्यः भूमिं परितः भ्रमति इति जगतः समस्तजनाः वदन्ति स्म किन्तु कोपर्निकस् तेषां वचनं न अङ्गीकृतवान् नरेन्द्रः भवान् मह्यं तत्त्वशास्त्र इतिहासपुस्तकं ददाति वा मास्टरः किं लूयिसस्य वा नरेन्द्रः तत् मास्तु उबेर्वेग्विरचितं ददातु जर्मनीदेशीयेन लिखितं पठितुम् इच्छामि मास्टरः इदानीं त्वम् अहम् एतं वृक्षं पश्यामि इव कोपि भगवन्तं दृष्टवान् अस्ति वा इति पृष्टवान् यदि भगवान् मनुष्यरूपेण तव पुरतः एव आगत्य अहं भगवान् इति वदति तर्हि तस्मिन् तव विश्वासः भवति वा लेसरस् कथां त्वं स्मरसि वा लेसरस् यदा परलोकं गतवान् तदा तत्र एब्राहं प्रति अवोचत् अहम् अवतीर्य भूमिं गत्वा तत्र मम बन्धुमित्राणि सर्वाणि परलोकः नरकः इत्यादयः सर्वे सन्ति इति उक्त्वा आगच्छामि इति तदर्थं एब्राहम् अब्रवीत् त्वं गत्वा तथा वदसि चेत् ते तत् विश्वसन्ति वा यः कोपि बुद्धिहीनवाचाटः एवं सर्वं वदन्नस्ति इति ते भावयन्ति इति परमहंसः भगवन्तं विचारद्वारा प्राप्तुं न शक्यते विश्वासेन एव भगवज्ञानं विज्ञानं भगवदनुभवं च प्राप्तुं शक्यते विश्वासेन एव तस्य दर्शनं सम्मेलनं सर्वं लभ्यते इति वदति